शिशुसंस्कृतं हस्तकुटुम्बम् एषः स्नेहालुः तातः एषः स्नेहालुः तातः इति अंगुष्ठः। निकटे निवससि ननु माता निकटे निवससि ननु माता इति तर्जनी। ज्येष्ठा पुत्री दीर्घतमा ज्येष्ठा पुत्री दीर्घतमा ज्येष्ठा पुत्री दीर्घतमा इति मध्यमा। तस्याः भगिनी मनोरमा तस्याः भगिनी मनोरमा इति अनामिका। कनिष्ठबाला अन्ते च कनिष्ठबाला अन्ते च कनिष्ठबाला अन्ते च इति कनिष्ठिका। हस्तकुटुम्बं मम पश्य हस्तकुटुम्बं मम पश्य हस्तद्वयेन प्रणमामि हस्तद्वयेन प्रणमामि हस्तद्वयेन प्रणमामि आशीर्वादं विन्दामि आशीर्वादं विन्दामि।